नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अपश्चात्तात् अपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोदरात्तात् अवाधरात्तात् सर्वतोमान् पाहि पाहि समन्तात् त्वं वाङ्मयस्थं चिन्मयः त्वम् आनन्दमयस्थं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगितं तत्त्वोज्जायते सर्वं जगितं त्वयिलमेष्यति सर्वं जगितं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभुर्भुवस्वरो गणादिपूर्वमूर्छाय वर्णादितदनन्तरम् अनुस्वारपरतरः अर्धेनुसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्त्यरूपं बिन्दुत्तररूपं नादस्सन्धानं सहितासन्धि सैषा गणेशविद्या गणकृषि निच्छ्रुत गायत्री छन्दः गणपतिर्देवता ओं गणगणपतये नमः ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंती प्रचोदयात् एकदंतं चतुर्हस्तं पाशमं कुशधारणं रदं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगंधानुलिप्तांगं रक्तपुष्पेषु पूजितं भक्तानुकंपिनं देवं जगत्कारणं अच्युतं आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्वरं एवं ध्यायन्ति यो नित्यं स योगी योगिनावरा नमो व्रातपतये नमो गणपतये नमः प्रमत्पतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।